प्रादुर्भूतो विराट्रेऽस्मिन् कीर्तिवृत्तं ददातु मे क्षुद्धिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अबोधिमसमृद्धिं च सर्वात्मनुदत मे गृहात् गन्धद्वाराधुराधर्षां नित्यपुट्टां गरीषिणीः ईश्वरी सर्वभूतानां तामिहोपक्वये श्रियं मनसक्कामपापूति मास सत्यमसीमहे पशूनां रूपमन्नः समये श्रेयतां यतः कर्तमेन प्रजाभूता मयि सम्भवगत्तमा श्रियं मासय मे मूले मातरं पद्ममालिनी आप सृजन्तस्निग्धानि सिक्लेतवस मे गृहे विसदेवीं मातरग्श्रियं वासय मे मूले आर्द्रां पुष्करणीं पुष्टिं सुवर्णाम् एव मालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मघावः आर्द्रां ह्यकरणीं न्यट्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मघावः तां महाभगजातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभूतं स्योद्वान् पुरुषानगं महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवक्षशोभामानं महीयते धान्यं धनं वसुं भगपुत्रदा सरसं वत्सरं दीर्घमायुः ॐ जातवेदसे सुनवाम सोममराधीयतो निदहादिवेदः सनःपरिषदि दुर्गाणि विश्वभावेव सिन्धुञ्जनिदाग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु युक्ताः दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः तत्ते बहुलानुर्वे भवादोगायतनयाय संयोः यस्मादिवो दुर्गः नागवेदस्सिन्धुन्ननावादुरिदादिपर्षे अग्ने अत्रिवन्मनसा गृणानोः स्वागं भोज्यविदाधनूनाः पुतनाचिदयं जगमानमुग्नमग्निगं उभेम परमां ददत्ताः चित् शनः परिषदति दुर्गा भद्रक्षामद्देवो अतिदुरिदाद्यग्निः तत्रोषिकमेड्यो अध्वरेषु सनाच्चहोदानं यच्च सच्चि स्वाञ्चाग्ने ननुवं विप्रयस्वात्मप्यन्दसौपगमाय तस्वा ओभिद्युक्तमयि जो निषिक्तन्तवेन्द्रविष्णोरनुसञ्जरेम लोकैकवादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात् ॐ शान्ति शान्ति ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नो शास्ता प्रचोदयात् ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नो शास्ता प्रचोदयात् ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नो शास्ता प्रचोदयात् आविर्भीर्भिर्यततो नमो नमः ध्याये हरिवो वर्धमानः यदा भोक्तृभूषितपादो अदयेष्याम ब्रह्म प्रावादित्मदं लोमासीत् ॐ शान्ति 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 हरिः ॐ नमः पार्वतीपतये हर हर महादेव।